विश्वं विष्णुः वषट्कारः भूतभव्यभवत्प्रभुः भूतकृतभूतभृत् भावः भूतात्मा भूतभावनः भूतात्मा परमात्मा मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी चेतग्रः अक्षरः योगः योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणु भूताधिनिधिरव्ययः सम्भवः भावनः भर्ता प्रभुः प्रभुः ईश्वरः स्वयंभुः शम्भुः आदित्याः पुष्कराक्षः महासुनः अनादिनिधनः धाता विधाता धातुरुत्तमः अप्रेमेयः ऋषिकेशः पद्मनाभः अमरप्रभुः विश्वकर्मः मनुः त्वष्टा स्तविष्ठः स्थविरो ध्रुवः आग्रहः शाश्वतः कृष्णः लोहिताक्षः प्रतर्दनः प्रभुः तस्य त्रिकाकुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणः ज्येष्ठः श्रेष्ठा प्रजापतिः हिरण्यगर्भः भूगर्भः माधवः मधुसूदनः ईश्वरः विक्रमः धन्वी मेधावी विक्रमः क्रमः अनुत्तमः दुराधर्षः कृतज्ञः कृतिः आत्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहा संवत्सरः व्यालाः प्रत्ययः सर्वदर्शिनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिः अच्युतः वृषा कपिः अपेयात्मा सर्वयोगविनिसृतः वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षः वृषकर्मः वृषाकृतिः रुद्रः बहुशिरः बभ्रुः विश्वयोनिः शुचिश्रवः अमृतः शाश्वतः स्थाणुः वरारुहः महातपः सर्वगः सर्वविद्भानुः विश्वकोशेन जनार्दनः वेदः वेदविद् अव्यङ्गः वेदाङ्गः वेदविद्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्दृष्टः चतुर्भुजः भ्राजिष्णुः भोजनं भोक्ता सहिष्णुः जगदादिजः अनघः विजयः जेता विश्वयोनिः पुनर्वसुः उपेन्द्रः वामनः प्रांशुमोघः शुचिः ऊर्जितः अतीन्द्रः सङ्ग्रहः सर्गः घृतात्मा नियमः यमः वेद्यः वैद्यः सदा योगी वीरः माधवः मधु अतीन्द्रिः महामाया महोत्साहः महाबलः महाबुद्धिः महावीर्यः महाशक्तिः महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिघृतः महेश्वासः महीभर्ता श्रीनिवासा सताङ्गिरः
अनिरुद्धः सुरानन्दः गोविन्दः गोविदांफतः मरीचिः दमनः हंसः सुपर्णः भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक् सिंहासनधाता सन्धिमान् स्थिरः अजः दुर्मषणः शास्ता विस्त्रात्मा सुरारिः गुरुः गुरुतमः धाम सत्यः सत्यपराक्रमः निमिषः अनिमिषः शृङ्गवी वाचस्पतिवदारधिः अग्रणीः ग्रामणीः श्रीमान् न्यायः नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनः निवृतात्मा संवृतः संप्रवर्धनः अहसंवर्तकः वहिन् अनिलः धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृका विश्वभुक विभुः सत्कर्ता सत्कृतः साधु जन्ः नारायणः नरः असंख्यः अप्रेयात्मा विशिष्टः शिष्टकृतः शुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभः विष्णुः वृषपर्वः वृषोदरः वर्धनः वर्धमान विविक्तः श्रुतिसागरः सुभुजः दुर्धरः वाग्मी महेन्द्रः वसुधः वसुः नैकरूपः बृहद्रूपः क्षिपिविष्टः प्रकाशिनः ओजस्तेजोद्धुतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरः मन्त्रः चन्द्राशुः भास्करद्युतिः अमृताशोद्भवः भानुशशुबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्या भवन्नाथः पवनः पावनः अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तः नैकमाया महाशनः अदृश्यः व्यक्तिरूपः सहस्राजितः अनन्तजित् इष्टः विशिष्टः शिशेष्टः शिखण्डी नहुषः वृषः क्रोधया क्रोधकृत्कर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदः वासवानुजः अपां निधिः अधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्धरः स्कन्धरः धूर्यः वरदः वायुवाहनः वासुदेवः बृहद्भानुः आदिदेवः पुरन्दरः अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मिनीभीक्षणः पद्मनाभः अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्दिः ऋद्धः वृद्धात्मा महाक्षः गरुडध्वजः अतुलः शरभः भीमः समज्ञः हविर्हरिः सर्वलक्षणलक्षण्य लक्ष्मीवान् समन्तिजयः विक्षरः रोहितः मार्गः हेतुः दामोदरः सहः महीधरः महाभागः
वेगवान् अमिताशनः उद्भवः क्षोभणः देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहना गुहा व्यवसायः व्यवस्थानः संस्थानः स्थानन्दध्रुवः परर्धिः परं स्पष्टः तुष्टः पुष्टः शुभेक्षणः रामः विरामः विरजः मार्गः नेयः नयः अनयः वीरः शक्तिमतां श्रेष्ठः धर्मः धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तः वायुः अधोरक्षजः ऋतुः सुदर्शनः कालः परमेष्टिः परिग्रह उग्रः संवत्सरः दक्षः विश्रामः विश्वदक्षिणः विस्तारः स्थिराणुः प्रमाणं बीजमव्ययम् अर्थः अनर्थः महाकोशः महाभोगः महाधनः अनिर्विण्णः स्थविष्ठः अभूवः धर्मयूपः महामखः नक्षत्रनेमिः नक्षत्री क्षमः क्षामः समीहनः यज्ञः इज्यः महेज्यः क्रतुः सत्रं सतां गिरः सर्वदर्शी विमुक्तात्मा सर्वज्ञः ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरः जितक्रोधः वीरबाहुः विदारणः स्वापनः स्ववशः स्वापी नैकात्मा नैककर्मकृत् वत्सरः वत्सलः वत्सी रत्नगर्भः धनेश्वरः धर्मगुभ धर्मकृत धर्मी सत् असत् क्षरम् अक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभीस्तिनेमिः सत्त्वस्थः सिंहः भूतमहेश्वरः आदिदेव महादेवः देवेशः देवभृद्गुरुः उत्तरः गोप्तिः गोप्ताः ज्ञानगम्यः पुरातनः शरीरभूतभृत् भोक्ताः कपीन्द्रः भूरिदक्षिणः सोमपः अमृतपः सोमः पुरुजितः पुरुषोत्तमः विनयः जयः सत्यसन्धः दर्शाहरः सात्वतां पतिः जीवः विनयिता साक्षी मुकुन्दः अमितविक्रमः अम्भोनिधिः अन्तात्मा मयोदधिशयः अन्तकः अजः महार्यः स्वभाभाव्यः जितामित्रः प्रमोदनः आनन्दानन्दनः नन्दासत्यधर्मः त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञामेदिनीपतिः त्रिपदः त्रिशाधक्षः महाशृङ्गः कृतान्तकृत महावराह गोविन्दः सुषेणः कनकान्दिः गुहागभीरः गहनः गुप्तः चक्रगदाधरः वेदाः स्वाङ्गाः अजितः कृष्णः दृढः शङ्करोर्ष अच्युतः वरुणः वरुणः वृक्षः पुष्कराक्षः
महामनः भगवान् भगः आनन्दे वनमाली हलायुधः आदित्या ज्योतिरादित्यः सहिष्णुः गतिसत्तमः सुन्धवा खण्डपरशुः दारुणः द्रविणप्रदः दिवः स्पृक सर्वदृग्व्यासः वाचस्पतिरयो निजः त्रिसाम सामगः साम निर्वाणं भेषजं भस्कः संन्यासकृत समः शान्तः निष्ठः शान्तिः परायणं शुभांगः शान्तिदः श्रेष्ठा कुमुदः कुवलेशयः गोहिता गोपति गोप्ता वृषभाक्षः वृषप्रियः अनिवर्ति निर्वृतात्मा संक्षेप्ता क्षेमकृत शिवः शिववत्वत्साः श्रीवासाः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वच्छः स्वङ्गः शतानन्दः नन्दिः ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा संकीर्तिः छिन्नसंशयः उदीर्णः सर्वसत्तक्षुः अनीशः शाश्वतः स्थिरः भूषयः भूषणः भूतिः विशोकः शोकनाशनः अर्चिष्मान् अर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धः अप्रतिरथः प्रद्युम्नः अमितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवा केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देशव्यवपुः विष्णुः वीरः अनन्तः धनञ्जयः ब्राह्मण्यः ब्रह्माकृतः ब्रह्मा ब्रह्मो ब्रह्माभिवर्धनः ब्रह्माविद् ब्राह्मणः ब्रह्मी ब्राह्मज्ञः ब्रह्माण्डप्रियः महाकर्मः महाकर्मा महातेजा महोरगः महाक्रतुः महायज्वा महायज्ञः महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतः रणप्रियः पूर्णः पूरयितः पुण्या पुण्यकीर्तिः अनामयः मनोजवः तीर्थकरः वसुरेताः वसुप्रदः वसुप्रदः वासुदेवः वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनः यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासः वासुदेवः सर्वासुनिलयः अनलः दर्पः दर्पदः द्रप्तः दुर्धरः अथापराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिः अमूर्तिमान् अनेकमूर्तिः अव्यक्तः शतमूर्तिः शताननः एकः
नेकः सवः कः किं यतः तत् पद्मनुत्तमं लोकबन्धु लोकनाथः माधवः भक्तवत्सलः सुवर्णवर्णः हेमाङ्गः वराङ्गः चन्दनागतिः वीरः विष्मः शून्याघ्रताशी अचलः चलः अमानी मानदः मान्यः लोकस्वामी त्रिलोकधरक सुमेधा मेधजः धन्या सत्यमेधा धराधरः तेजोवृषः द्युतिधरः सर्वसत्भृताम्बरः प्रग्रहः निग्रहः विग्रहः नेकशृङ्गः गदाग्रजः चतुर्मूर्तिः चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविद् एकपात समावर्तः निर्वर्तात्मा दुर्जयः दुरतिक्रमः दुर्लभः दुर्गमः दुर्गः दुरावासः दुरारिः शुभाङ्गः लोकसारङ्गः सुतन्तुः तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दररत्ननाभः सुलोचनः अर्कः वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुः अक्षोभ्यः सर्ववागीशयः महाहृदः महागर्तः महाभूतः महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनः अनिलः अमृतांशः अमृतवपुः सर्वज्ञः सर्वोन्मुखः सुलभः सुरतः सिद्धः शत्रुजितः शत्रुतापन्नग्रोधः उदुम्बरः अश्वस्थः चाणूरार्धनिषूदनः सहस्रारिचुर सप्तजिह्वः सप्तधाः सप्तवाहनः अमूर्तिः अनघः अचिन्त्यः भयकृतः भयनाशनः अणुव्रतः कृशः स्थूलः गुणभृतः निर्गुणः महान् अघ्रतः स्वघ्रतः स्वास्थ्यः प्रागंवशः वंशवर्धनः भारभृतकथितः योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णः वायुवाहनः धनुर्धरः धनुर्वेदः दण्डः दमितः दमः अपराजितः सर्वसः अनियन्ता नियमः अयमः सत्त्ववान् सात्विकः सत्यः सर्यधर्मपराक्रमः अभिप्रायः प्रियार्यः अहर्यः प्रियकृतः प्रीतिवर्धनः विहायसगतिः ज्योतिः सुरुचिः हुतभुक् विभुरविः विरोचनः सूर्यः सविता रविलोचनः अनन्तः हुतभुक् भोक्ता सुखदः नैकजः अग्रजः अनिर्विष्णः सदात्मर्षिः लोकाधिष्ठो नाम अद्भुतः सनातनं तमः कपिलः कपिः अव्ययः इस्तविस्तदः इस्तविस्तकृतः स्वास्तिः स्वास्तिभुक् स्वास्तिदक्षिणः
अरौद्रः कुण्डली चक्री विक्रमी ऊर्जितशासनः शब्दगतिः शब्दसः शिशिरः सर्वश्रीकरः अक्रूरः पेशलः दक्षः दक्षिणः क्षमिणाम्बरः विद्युत्तमः वीतभयः पुण्यश्रवणकीर्तनः उत्तारणः दुष्कृतिः पुण्यः दुष्प्रश्नाशनः वीरः रक्षणः सन्तः जीवनः पर्यवस्थितः अनन्तरूपः अनन्तश्रीः जितमन्युः भयापः चतुरक्षः गम्भीरात्मा विदिशः व्यादिशः दिशः अनादि भूर्भुवः लक्ष्मी सुवीरः रुचिराङ्गदः जननः जनजन्मादिः भीमः भीमपराक्रमः आधारनिलयः आधातः पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदः एकात्मा जन्ममृत्युगरार्जितः भूर्भुवः स्वः स्तरुः तारः सविताः प्रपितामहः यज्ञः यज्ञपतिः यज्वा यज्ञाङ्गः यज्ञवाहनः यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगृहम् अन्नम् अन्नादः आत्मयोनिः स्वयं जातः वैशाखनः सामगायनः देवकीनन्दनः श्रेष्ठा शक्तिशः पापनाशनः शङ्खभृत् नन्दिकी चक्री सारगन्धन्वा गदाधरः रथाङ्गपाणिः अक्षोभ्यः सर्वप्राणायुधः